ओम नमो वामव्रताय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। यः अस्माभिः प्रथमसूत्रस्य विवेचनं कृतं। एकसूत्राधिकरणम् एकाधिकरणं सूत्रमस्य प्रथा वर्तते। अतएव विषयो विषयश्चैव पक्षः पूर्व उत्तरौ प्रयोजनं फलं चैव अधिकरणस्य लक्षणं। अधिकरणं पंचविधं मतम्। पंचानाम् अत्र विवेचनं जातम्। अनेन पंचानाम् अत्र एकस्मिन्नेव सूत्रे पंचानां सिद्धिर्भवति। अतएव प्रोक्तं यत् एकाधिकरणम् इदं सूत्रम्। संग्रहश्लोकः आसीत्। तत्र ग्रन्थारम्भहेतुः ग्रन्थारम्भः तत्र न विचारणीयं शास्त्रम् इति वादिना प्रतिज्ञातं। तत्र आसीत् तस्य सर्वान्ते द्विभिः श्लोकभिः अनेन निर्णीतम्। ये पठ्यतम् अयमात्मा अयम् अत्र अयमधिकरणार्थ संग्रह। आत्मा ब्रह्मेत्यदि तस्फुरति स तु सदा निर्विशेषः सचेत् स्यात्। तस्यास्ति तस्यातीतस्य बुद्धेः सरणिमिह नयैः वेदवार्ता आत्मनः अपरिच्छेद्यत्वम् एतावता द्विविध परिच्छेदराहित्यम् एतावता स्थापितम्। एकस्तु भवति स्फुट करतलामलगतवत् स्फुटः अतैव परिच्छेद्यत्वं नास्ति। द्वितीयः ज्ञानस्य ज्ञेयपरिच्छेद्यत्वात् द्विविधः तत्रापि परिच्छेदः नास्ति। तद्ज्ञानात् सर्वजीवा वर्णनिरवधि द्रव्यपाशात् निवृत्ते को वा मुक्तेः प्रसंगस्तदविषयफलं ग्राह्यमेतत् न शास्त्रम्। प्रथमेन वादिना यत् विप्रतिपत्तिः क्रियते तस्य संग्रहः वर्तते। द्वितीये ब्रह्मय्यर्थानुगत्या निरतिशयगुणं तत्कथं जीव एव इत्युक्तं श्रुत्या तदन्नं मन इति च कथं चोक्तम् इत्यादि चिन्त्यम्। तत्र निरतिशयगुणः जीवः जीव एव नाना वा ब्रह्मण अभिन्नः वा ब्रह्म एव जीवः वा तत्र जीव एव ब्रह्म वा इति तत्र संदेहे सति अस्य विचार्यत्वं भवति। जातस्यास्य प्रसादात् प्रतिपशु नियतानन्तशक्तिर्मलस्य क्षीयेत एकैकशक्तिस्तदिह न विषये नैव साध्ये युक्तिः अयुक्तिः। एवं उत्तराधिकरणेषु अपि पूर्वोत्तरपक्षसंग्रहश्लोकाः चतुर्मतसारे अस्मिन् निबद्धा द्रष्टव्याः। अत्र टिप्पण्यां भवतां PDF इत्यस्मिन् वर्तते। वर्तते शिवाभ्यां नमः। शिवाभ्यां नमः। अत्र श्रीमन्तो अप्यय दीक्षितेन्द्राः सुकृते चतुर्वशलेः संदेहे सर्वेषामपि पूजने सुमनसाम् अप्याहृता ज्ञानजिता श्लाघ्यश्लोकपरम्पराधिकरणे श्वासादितप्रौढिमा ये यत्र ग्रन्थकर्तुः महिमा ग्रन्थकर्तुः स्तुतिर्वर्तते अस्मिन्। तद् द्वितीये तृतीये परिच्छेदे यत्र सम्पूर्णं ग्रन्थम् उद्दिश्य उक्तं स्वयं मोहनीयं सरलं वर्तते, प्राञ्जलम् अस्ति। इहोद्दिष्टस्य पठ्यताम्। इहोद्दिष्टस्य ब्रह्मणो। अच्छा, द्वितीयं भवति
अथ जन्माधिकरणम, जन्माधिकरण जन्माधिकरणे जन्माद्यस्य यतः, जन्माद्यस्य जन्माद्यस्य यतः तदनन्तरं तत्तु समन्वयात् ईक्षतेर्न शब्दं गौणश्चेन्न आत्मशब्दोप वर्तते। तत् किं वदति शास्त्र किं तृतीयं किमस्ति तृतीयं शास्त्रयोनित्वात्, शास्त्रयोनित्वात् शास्त्रयोनित्वादिकरणं द्वितीयं वर्तते। अस्माभिः केवलं चतुस्सूत्री मात्रं पठ्यते। अग्रे इहोदिष्टस्य ब्रह्मणो यन्निश्चायकं तल्लक्षणं किम् इत्याकाङ्क्षायां वाधिकरणे इहोदिष्टस्य ब्रह्मणो यन्निश्चायकम् एकं वाक्यं पठ्यतां भाष्ये। तदनन्तरम् असुबोद्घातः तद्लक्षणया लक्षणया अविधायकं द्वितीयम् अधिकरणम् अवतारयति भगवान् सूत्रकारः जन्माद्यस्य अधिकरणं यतः इह संगतिं प्रदर्शयन्। दिवाकर जी आगता? हाँ, दिवाकर जी आगता। इहोद्दिष्टस्य ब्रह्मणो यन्निश्चायकं तल्लक्षणं किम् इत्याकाच संगतिं प्रदर्शयन् उत्तराधिकरणम् अवतारयति इह इति। उत्तराधिकरणम् अग्रे वक्ष्यमाणं पूर्वाधिकरणे ब्रह्मणस्रवात्मना परिच्छेद्यत्वा संभवेपि लक्षणामुखेन इतरव्यावृत्ततया परिच्छेद्यत्वं संभवति इत्युक्तवतः सिद्धान्तिनः तत्तत्परिच्छेदत्वेन अभिमतं यल्लक्षणं तन्न संभवति इत्यर्थकेन ब्रह्मणो यन्निश्चायकं तल्लक्षणं किम् इति अनेन आक्षेपिकी पूर्वाधिकरणसंगतिर्दर्शिता। स्पष्टम्? इह इति पदेन इह इत्यादिवत् उद्दिष्टस्य ब्रह्मणः उद्दिष्टस्य पूर्वं यत् जिज्ञास्य ब्रह्मणः उद्दिष्टस्य इति ब्रह्मविशेषणेन उद्देशानन्तरं लक्षणकथनस्य अवसर इत्यवसररूपा तत्संगतिर्दर्शिता। उद्दिष्टस्य ब्रह्मणः तत्र लक्ष्य किं लक्ष्योद्देश्यत्वं तत्संगतिर्दर्शिता। ननु उद्देशो नाम मात्रेण वस्तुसंकीर्तनम् इति नैयायिकाः। नैयायिकानां मते उद्देशो भवति यदा उद्देशप्रकरणं भवति तर्कसङ्ग्रहादौ तत् केवलं नामोल्लेखमात्रं भवति, वस्तुसंकीर्तनं तु तद् ब्रह्मणो यन्निश्चायकम् उद्दिष्टस्य ब्रह्मणः इति पदेन किम् अभिप्रेतम्? ततो न ब्रह्मणः न चात्र प्रथमसूत्रे ब्रह्मणो नाम मात्रेण संकीर्तनम्। तत्र तु उपायान्तरेण ब्रह्म इति पदेन परब्रह्म इति निर्दिष्टं। ब्रह्म इति पदेन अन्यत्र अग्निः, इंद्रः, सोमः, अर्कः और अन्ये नारायणः इत्यादिषु यत् ब्रह्मपदस्य संगति तत् केवलं कार्यब्रह्मपर एव वर्तते इत्येव निर्णीतम्। न च प्रथमसूत्रे ब्रह्मणो नाममात्रेण संकीर्तनं किन्तु तस्य विषयत्वप्रयोजनत्वज्ञापनोपयोगी जिज्ञासा कर्मत्वं प्रतिपादयन्त्या षष्ट्यापि परामर्शो अस्ति। तत्सम्बन्धे षष्टिः अतो न ब्रह्मणः उद्दिष्टत्व उक्तिर्युक्ता इति चेत् न। तो प्रथमे इह उद्दिष्टस्य ब्रह्मणः, अत्र उद्दिष्टस्य ब्रह्मणः तत्र उद्देशो हि नाम संक्षेपेण नामोल्लेखमात्रं नाममात्रेण अत्र उद्दिष्टस्य ब्रह्मणः इति अत्र समीचीनं नास्ति प्रयोगः उद्देश इति पदस्य। अत्र नाममात्रेण नैयायिकानां मतं वर्तते। उद्देशो हि नाममात्रेण वस्तुसंकीर्तनम्। नैयायिकानाम् एव तु प्रमाणप्रमेय इत्यादि सूत्रे प्रमाणादीनाम् उद्दिष्टत्वव्यवहारो न संगच्छते। अतो न ब्रह्मण उद्दिष्टत्वो युक्तिः इति चेत् न लुप्तषष्ट्यर्थस्यापि नाम्नैव लक्षणीयतया। लुप्तषष्ट्यर्थः
ब्रह्म जिज्ञासा इत्यस्मिन् एकं सूत्रं वर्तते प्रत्ययलोपे प्रत्ययलक्षणं यत्र न तत्र प्रत्ययविषये विभक्तयः अपि प्रत्ययाः भवन्ति सुबन्त सुबन्त प्रत्यये एव भवति षष्ठी किं भवति ञियोसु नसोसाम् इत्यादीनामपि प्रत्ययानां लुप्तषष्ट्यर्थस्यापि नाम्नैव लक्षणीयतया अतिरिक्तेन अत्र कर्मसङ्कीर्तनाभावेन नाममात्रेण सङ्कीर्तनम् इति उद्देश्यलक्षणस्य अक्षतेः एकः पक्षः। द्वितीयः नैयायिकानामेव तु प्रमाणप्रमेय इत्यादि सूत्रे प्रमाणादीनाम् उद्दिष्टत्वव्यवहारो न संगच्छति तेषां नाम तत्र उद्दिष्टत्वेन नैयायिकानाम् एव तु प्रमाणप्रमेय इत्यादि सूत्रे प्रमाणादीनाम् उद्दिष्टत्वव्यवहारो न संगच्छति यतोहि अग्रे तद् प्रथमे सूत्रे केवलम् एतेषां प्रमाणप्रमेय किमत् संशयप्रयोजन प्रथमं सूत्रं किं वर्तते न्यायशास्त्रस्य प्रथमं सूत्रं प्रमाणप्रमेय संशयप्रयोजन प्रमाणप्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानां तत्त्वज्ञानानि निश्रेयसादिगमः तत्र केवलम् एतेषामेव उद्देश्यत्वं भवति न इत्यादि सूत्रे प्रमाणादीनामपि उद्दिष्टत्वव्यवहारो न संगच्छति तेषां निश्रेयस हेतु ज्ञानकर्मत्वेन श्रूयमाण षष्ट्या प्रतिपादनात् प्रमाण प्रमेय इत्यस्मिन् सूत्रे यदि तु नाममात्रेण इति मात्रपदेन नञ इव युक्तन्याय साम्यात् नामसदृशेन प्रातिपदकान्तरेण संकीर्तनं व्यवच्छिद्यते तावतापि प्रमाकरणं प्रमाणम् इत्यादि लक्षणवाक्यान्तर्गत प्रमाणादिनाम्ना संकीर्तने उद्देश लक्षणाति अतिव्याप्ति वर्तनस्य फलस्य सिद्धेरित्युच्येत तदा ब्रह्म जिज्ञासा इत्यत्र लुप्तषष्ठी एव स्मृता स्वार्थं प्रतिपादयति इति पक्षावलम्बनम् अवलम्बनेपि ब्रह्मणो नोदिष्टत्वहानिः अत्र इह उद्दिष्टस्य ब्रह्मणः अत्र अस्मिन् भाष्ये उद्दिष्टपदस्य मीमांसा क्रियते वादिनां मते तत्र उद्दिष्टपदं केवलं नामोल्लेख नाम संकीर्तन मात्राय भवति अतएव अस्मिन् उद्दिष्टम् उद्देश्य इति पदं समीचीनं नास्ति अत्र सिद्धान्तिना अस्य समर्थनं क्रियते पक्षावलम्बने अत्र मात्रपदेन नामातिरिक्तस्य शब्दमात्रस्य नापि प्रातिपदिकरूपस्य व्यवच्छेदो विवक्षितः एका प्रथमे तु ब्रह्मणः उद्दिष्टत्वहानिर्न भवति ब्रह्मणः उद्दिष्टत्वहानिर्न भवति और मात्रपदेन यह उद्दिष्टस्य ब्रह्मण नाममात्र यत् भवता प्रोक्तं तत्र नाममात्रपदेन न नामातिरिक्तस्य शब्दमात्रस्य नापि प्रातिपदिकस्य नापि प्रातिपदिकरूपविवच्छेदो विवक्षितः नाममात्रेण वस्तु संकीर्तनं यत् प्रोक्तं तत्रापि तस्यापि अत्र व्यवच्छेदः न विवक्षितः स्पष्टं किन्तु अर्थगत्या ज्ञानविषयत्वातिरिक्त धर्मवैशिष्ट्य समर्पक शब्दस्य इति प्रमाणादीनाम् एव उद्दिष्टत्वं सिद्ध्यति न ब्रह्मणा इति चेत् ननु तु अर्थगत्य स्वार्थगत्यानि ननु तु अर्थगत्या ज्ञानविषयत्व अतिरिक्त धर्मवैशिष्ट्य समर्पक शब्दस्य प्रमाणादीनाम् एव उद्दिष्टत्वं सिद्ध्यति ब्रह्मणः इति चेत्
ये तृतीया शंका भवति। ये समर्पकत्वात् समर्पकशब्दस्य प्रमाणादीनाम् एव उद्दिष्टत्वं सिद्ध्यति। ये प्रमाणादीनां नैयायिकमते प्रथमसूत्रे प्रमाण प्रमेय संशय प्रयोजन इत्यादिषु प्रमाण इत्यादि पदानाम् उद्दिष्टत्वं सिद्ध्यति न ब्रह्मणः इति चेत् न विनिगमनाविरहेण इच्छाविषयत्वातिरिक्त धर्मवैशिष्ट्य समर्पक शब्द व्यवच्छेदः तेन विवक्षित इति ब्रह्मण एव उद्दिष्टत्वं लभ्यते न प्रमाणादीनाम् इति वैपरीतस्यापि वक्तुं शक्यत्वात्। भवता प्रमाणादीनाम् उद्देश्यत्वं यत् प्रोक्तं प्रमाणादिषु एव उद्देश्यत्वं भवति न तु ब्रह्मणा। यत् भवता यत् प्रतिज्ञापितं तद् विपरीतम् अपि शक्यते। ब्रह्मणः उद्देश्यत्वं नास्ति, प्रमाणादीनाम् उद्देश्यत्वं नास्ति और ब्रह्मण अस्ति एव इत्यपि वक्तुं शक्यते। अतिरिक्त इत्येव निवेशयितुं वैपरीत्यस्यापि वक्तुं शक्यत्वात् लाघवानुसरणे तु ज्ञानेच्छा साधारण्येन विषयत्वातिरिक्त इत्येव निवेशयितुं युक्तम्। दिवाकर महाभागा ग्रंथ वर्तते भवतां पुरतः। दिवाकर जी इदानीं मार्गे अस्मि। मार्गे सन्ति भवता स्मार्यन्ते रामसलाई महाभागापि स्मार्यन्ते। रामसलाई महाभागा अद्य तत्र अतिवृष्टिः जाता। तेषां दूरभाषं समागतं ते प्रतिपादितं यत् इंटरनेट इत्यस्य सुविधा पर्याप्तमात्रायां नास्ति। जी लाघवानुसरणे तु ज्ञानेच्छा साधारण्येन विषयत्वातिरिक्तेनैव निवेशयितुं युक्तं। ब्रह्मजिज्ञासा इति मात्रे इति अत्र इष्यमाणज्ञानविषयत्वस्यैव ब्रह्मण्यन्य अन्वय इत्यङ्गीकारे तु ज्ञानविषयत्वनिवेशे अपि ब्रह्मण उद्दिष्टत्व लाभस्य न क्षतिः। तत्र लाघवानुसरणे तु ज्ञानेच्छात्वस्य एव ब्रह्मणि अन्वय इत्यङ्गीकारे तु ज्ञानविषयत्वनिर्देशे अपि ब्रह्मणः लाभस्य न क्षतिः। यदि केवलं ब्रह्म उद्दिष्टस्य ब्रह्मणः इति पदे पद एव उद्देशपदः सुसंगतं ब्रह्म जिज्ञासा इति पदे नास्ति इति कश्चित् आक्षेपयेत् चेत् तस्य समाधाने उच्यते ब्रह्म जिज्ञासा इति अत्र इष्यमाणज्ञानविषयत्वस्यैव ब्रह्मणि अन्वय इत्यङ्गीकारे तु ज्ञानविषयत्वनिवेशेऽपि ब्रह्मण उद्दिष्टत्वालाभस्य न क्षतिः। यथावत् ब्रह्मणः उद्दिष्टत्वं यथावत् तिष्ठति। वस्तुतो विषयत्वस्य ज्ञानविषयत्वस्य वा निवेशने यदर्थमधिकृत्य प्रवर्तते तत्प्रयोजनं लौकिकपरीक्षकानां यस्मिन्नर्थे बुद्धिसाम्यं न सदृष्टान्तः यत् सिद्धाओ अन्यप्रकरणसिद्धिः सोऽधिकरणसिद्धान्त इत्यादि लक्षणसूत्रगतस्य नाम्ना लक्ष्यनिर्देशस्य उद्देश्यत्वापत्ते तदुभयम् अपि न निवेशयितुं युक्तम्। इदानीं नैयायिकानां मते उद्देश्यत्वं न भवति। कथं न भवति? यतोहि वस्तुतो विषयत्वस्य ज्ञानविषयत्वस्य वा निवेशने एकस्तु केवलं विषयत्वं भवति, अपरः भवति ज्ञानविषयत्वं। तस्य निवेशने यदर्थम् अधिकृत्य प्रवर्तते तत्प्रयोजनं संशय प्रयोजन इत्यादीनां व्याख्यानावसरे यत् अर्थम् अधिकृत्य प्रवर्तते तत्प्रयोजनं दृष्टान्तः किं? सिद्धान्त प्रयोजन लौकिकपरीक्षकानां यस्मिन्नर्थे बुद्धिसाम्यं स दृष्टान्तः। लौकिकपरीक्षकानां ये लौकिकपरीक्षकाः अवरा भवन्ति तेषां किञ्चित् यत् ज्ञान साम्यता भवति, बुद्धिसाम्यं भवति, तत् समानता येन स्फुरति यस्मिन् अर्थे तस्य नाम दृष्टान्तः। यत् सिद्धौ अन्यप्रकरणसिद्धिः सोऽधिकरणसिद्धान्तः। एकस्तु सिद्धान्तः
अपरः अधिकरणसिद्धान्तः। यद् सिद्धौ अन्यप्रकरणसिद्धिः। स्पष्टम्? सिद्धान्त इत्यादि लक्षणसूत्रगतस्य नाम्ना लक्ष्यनिर्देशस्य उद्देश्यत्वापत्तेः तदुभयमपि न निवेशयितुं युक्तम्। अधिकरण सिद्धांत इत्यादि लक्षणसूत्रगतस्य नाम्ना तल्लक्ष्यनिर्देशस्य उद्देश्यत्वात् तदुभयमपि न निवेशयितुं युक्तम्। लक्षणसूत्रं ब्रह्मजिज्ञासा अग्रे यद् भवति नाम्ना लक्ष्यनिर्देशस्य उद्देश्यत्वात् उद्देश्यत्वापत्तेः अत्र उद्देश्यत्वापत्तेः उद्देश्यत्वम् आपतति तदुभयमपि न निवेशयितुं युक्तम्। अन्यै अथैव कल्प्यते नाममात्रेण इति अत्र न करणे तृतीया किन्तु इयं भावे। ये नाममात्रेण वस्तु संकीर्तनं यत् नैयायिकानां मतं वर्तते तत्र नैयायिकेन इदानीं समतं समर्थ्यते। नाममात्रेण किं संकीर्तनं वस्तु संकीर्तनम् अत्र नाममात्रेण इति न करणे तृतीया किन्तु इयं भावे। करण तृतीया करणे अर्थे तृतीया न भवति किन्तु इयम् अर्थे भवति इयं भावे। तथा च रामसभा महाभाग संप्राप्तः आदि स्वामिपदं प्राप्ता कोटसा प्रमन्ते स्वामिपद नारायण। ये कथ्यते यत् अत्र नैयायिक न्यायसूत्राणां प्रथमे सूत्रे यत् उक्तम् उद्देशः नैयायिकानां मते उद्देशो नाममात्रेण वस्तु संकीर्तनं भवति इति नैयायिकाः। अत्र नाममात्रेण तृतीया करणे अर्थे नास्ति किन्तु यत् इयं इत्थं भावे अत्र इत्थं भावे इत्थं भूतलक्षणे इत्थं भूतलक्षणे अत्र नाममात्रेण नाम इत्थं भूतलक्षणे करणे तृतीया नास्ति। तथा च नामनैव प्रकारेण यद्वस्तुनः संकीर्तनं नाम समर्पित प्रवृत्तिनिमित्तेन प्रकारेण तदुद्देश इति लक्षणार्थः। प्रवृत्तिनिमित्तम् अपहाय नाममात्र विशेषित वस्तु प्रतिपत्त्यर्थस्य उद्देशस्य प्रवृत्तिनिमित्तं विहाय नाममात्र विशेषित वस्तु प्रतिपत्त्यर्थस्य उद्देशस्य प्रयोजक प्रयोजनाकांक्षायां तदर्थ विशेष अनभिज्ञतया तद्व्यवहाररहितस्य श्रोतुः तद्व्यवहारसिद्ध्यर्थं लक्षणायाः अभिदिधित्सया तज्जिज्ञासोत्पादनस्य तत्प्रयोजनत्वावगत्या लक्षणजिज्ञासा जननोद्देश्यकम् लक्षणजिज्ञासा जननोद्देश्यकं नाम विशेषित पदार्थाविधानम् उद्देश इति लक्षणार्थः पर्यवस्यति। उद्देशपदस्य इह उद्दिष्टस्य ब्रह्मणो यन्निश्चायकं लक्षणं यन्निश्चायकं लक्षणं व्याख्यातं तत्किम् इति इत्यस्यापि व्याख्या जाता। एवं गौतमीयेषु सर्वतंत्र प्रतितंत्राधिकरणाभ्युपगम संस्थित्यर्थान्तरभावात् सव्यभिचार विरुद्ध प्रकरण समसाध्य समातीत कालाः सव्यभिचार विरुद्ध प्रकरण समसाध्य समातीत कालाः हेत्वाभासाः। इदानीं हेत्वाभास यस्य व्याख्याने सर्वतंत्र प्रतितंत्र अधिकरणाभ्युपगम सर्वतंत्र प्रतितंत्र अधिकरण संस्थिति अर्थांतर भावात् सव्यभिचार विरुद्ध प्रकरण समसाध्य समातीत काला सम अतीत काला हेत्वाभासाः भवन्ति। ये कति हेत्वाभासा कति षट् भवन्ति कति भवन्ति इत्यादिषु उपदेशसूत्रेषु
पठ्यताम् अग्रे पठ्यताम्। सूत्रेषु सर्वतन्त्रादीनामभिः तत्तन्नामकाः केचित् सिद्धान्तविशेषादयः इत्येव श्रोतुः प्रतिपत्तिः। सर्वतन्त्रविरुद्धः स्वतन्त्राधिकृतोऽर्थः सर्वतन्त्रसिद्धान्तः। समानतन्त्रसिद्धः प्रतितन्त्रसिद्धः प्रतितन्त्रसिद्धान्त इत्यादि लक्षणसूत्र श्रवणानन्तरम् एवायं लक्षितः एवं लक्षणलक्षितः सिद्धान्तविशेषः सिद्ध सर्वसिद्धार्थ सिद्धान्त इत्यादि व्युत्पत्तिग्रहपूर्वकं तेन शब्देन व्यवहारः प्रवर्तते। प्रमाण प्रमेये इत्यादि सूत्रेपि प्रमाणादि शब्दे न प्रसिद्धार्थस्य ग्रहणम् अस्ति। प्रमाण शब्दे ल्युट् प्रत्ययस्य करणाधिकारणाद्यनेकार्थ साधारण्येन प्रसिद्धार्थस्यैव अव्यवस्थितत्वात् करणार्थेपि अलौकादि साधारण्येन चक्षुरादीनामेव प्रमाणतया ग्रहणालाभात् प्रमेयादि शब्दानामपि प्रमा विषयाद्यर्थकानाम् आत्मशरीरादिषु द्वादशु व्यवस्थित्व भावाच्च। व्यवस्थिति अभावाच्च चक्षुरादीनामेव प्रमाणतया ग्रहणालाभात् प्रमेयादि शब्दानामपि प्रमा विषयाद्यर्थकानाम् आत्मशरीरादिषु द्वादशसु आत्मशरीरादिषु द्वादशसु अत्र मन्ये नैयायिकानां मते द्वादशसु 10 ज्ञानेन्द्रियाणि मनबुद्धि इत्याहत्य 12 भवन्ति। व्यवस्थित्यभावाच्च अतो गौतमीयेषु उद्देशेषु नामविशेषितैः विशेषितैव सर्वत्र वस्तुनः प्रतिपत्ति इत्यस्य लक्षणानुगतिः। किं लक्षणम् इत्यस्मिन् लक्षणमेव आदौ लक्षणं व्याख्यायते। ब्रह्मजिज्ञासा इत्यत्र तु ब्रह्मणो नानाविधतया प्रतिपत्तिः किन्तु स्वरूपतो गुणतश्च बृहत्वेन प्रवृत्तिनिमित्तेन। अन्यथा प्रथमसूत्रेण ब्रह्मणो जीवान्यत्वासिद्ध्या तदधिनिर्णयस्य प्रयोजनस्य ततो निर्णयालाभात् न च ब्रह्मलक्षणवर्णनात् प्रागेव ब्रह्मशब्दार्थावधारणे व्यवहारस्तल्लक्षणस्य प्रयोजनं न स्यादिति वाच्यम्। स्वरूपतो गुणतस्य बृहत्वस्य ब्रह्मशब्द प्रवृत्तिनिमित्तस्य जगत्कारणत्वस्य ब्रह्मलक्षणस्य च मंत्रार्थवादादिभिः प्रशस्यमानेषु बहुषु देवता विशेषेषु शंकिततया तेषां मध्ये किं ब्रह्मेति अनवधारण प्राप्तो लक्षणसूत्रस्य देवतान्तरेभ्यो लक्षण व्यावर्तनेतर व्यावृत्त शिवैकान्तिक ब्रह्मत्व व्यवस्थापनार्थत्वात् तदुपजीवनेन ब्रह्मविदा अपनोति परमित्यादिषु ब्रह्मशब्देन शिव एव ग्राह्य इत्येवं प्रकारेण व्यवहारार्थत्वाच्च व्यवहारार्थत्वाच्च। अतएव चात्र व्यावृत्तिपूर्वकम् एव व्यवहार प्रयोजन सिद्धिः इति अनुनिष्पादितया व्यवहारो न प्रयोजनम् इत्यभिप्रेत्य प्रथम सूत्र भाष्ये ब्रह्मलक्षणेन एतद् इतर व्यापृति सिद्धिः दर्शिता। प्रथम सूत्र भाष्ये ब्रह्मलक्षणेन इतर व्यावृत्ति सिद्धि दर्शिता। इतर व्यावृत्ति ब्रह्म व्यतिरिक्तस्य व्यावर्तनम् न च वाच्यमुद्देश लक्षणे माभूत नाम विशेषितत्व विशेषणम् इति। अत्र वाच्यम उद्देश लक्षणे वाच्यम माभूत नाम विशेषितत्व विशेषणम् तदभावे त्रिविधास्य शास्त्रस्य प्रवृत्तिः उद्देशो लक्षणं परीक्षा चेति शास्त्र प्रवृत्तेः त्रैविध्य संकीर्तनस्य अपि उद्देश्यत्वापत्तेः। ब्रह्मणि उद्दिष्टस्य ब्रह्मणः अत्र उद्देशो हि नाम त्रिविधा शास्त्रस्य प्रवृत्तिर्भवति। उद्देशः
लक्षणं परीक्षा। उद्देशः यदि उद्देशः भवति, लक्षणं भवति, परीक्षा भवति। शास्त्रप्रवृत्तेः त्रैविध्यसङ्कीर्तनस्य अपि उद्देश्यत्वा प्राप्तेः। त्रिविधशास्त्रलक्षणस्य त्रिविधशास्त्रलक्षणस्य शास्त्रलक्षणेषु प्रथमं लक्षणं भवति उद्देशः। तज्जन्यानां विधात्रयजिज्ञासायां वस्तुतः तदन्तर्गतलक्षणविषयत्वस्यापि सत्त्वात्। विधात्रयजिज्ञासायां तदन्तर्गत्य उद्देशः त्रिषु यत् उद्देश इति अन्तर्भूतं तस्यापि विषयत्वस्य तस्यापि सत्त्वं न च लक्षणमात्रविषये इति विशेषणीयम्। एवमपि ब्रह्मजिज्ञासा इत्यत्र ब्रह्मसङ्कीर्तने उद्देश्यत्वासिद्धेः। तत्र केवलं नाममात्र वस्तुसङ्कीर्तनम् इत्यत्र नाममात्रेण वस्तुसङ्कीर्तनेन उद्देश्यत्वसिद्धिर्न भवति। तत्र तृतीयाधिकरण प्रभृतिनिरूपयिष्यमाण प्रमाणजिज्ञासा जननार्थत्वस्यापि सत्त्वात्। यदि ब्रह्मजिज्ञासा इत्यस्मिन् ब्रह्मसङ्कीर्तने उद्देश्यत्वं न सिद्ध्यति तो तत्र उद्देश्यत्वसिद्धेः कथं न सिद्ध्यति? यतोहि तृतीयाधिकरणप्रभृतिनिरूपयिष्यमाण प्रमाणजिज्ञासा जननार्थत्वस्य अपि सत्त्वात्। पुरा यत् तृतीया तत्र कथं भावे तृतीया भवति, न तु तृतीया। तृतीय अधिकरणप्रभृति तृतीय अधिकरणे तृतीयाधिकरणे किम् अस्ति? इक्षतेर्णा शब्दम् इक्षत्याधिकरणम्। तृतीयम् अधिकरणं किं भवति? शास्त्रयोनित्वाधिकरणं द्वितीयं, तृतीयं भवति तृतीयं शास्त्रयोनित्वाधिकरणं समन्वयाधिकरणं। वेदान्तशास्त्रे तृतीयं भवति समन्वयाधिकरणं। समन्वयाधिकरणे तत्र तृतीयाधिकरणप्रभृतिनिरूपयिष्यमाण प्रमाणजिज्ञासा जननार्थत्वस्यापि सत्त्वात्। एवमपि ब्रह्मजिज्ञासा इत्यत्र ब्रह्मसङ्कीर्तने उद्देश्यत्वा सिद्धेः। यदि ब्रह्मसङ्गीत नाममात्रसङ्कीर्तनं यत् प्रोक्तं तत्र ब्रह्मणः सङ्कीर्तनं नाम सङ्कीर्तनेन अपि उद्देश्यत्वं न सिद्ध्यति। तत्र तृतीयाधिकरणप्रवृत्ति तृतीयाधिकरणात् अग्रे निरूपयिष्यमाण प्रमाणजिज्ञासा जनार्थत्वस्यापि सत्त्वात्। तत्रापि उद्देश्यत्वं उद्देश्यावच्छेदकत्वं तदा परं भवति। लक्ष्यत्वावच्छेदकम् उद्देश्यत्वावच्छेदकम्। तत्र तृतीयाधिकरणप्रभृतिनिरूपयिष्यमाण अथातो धर्मजिज्ञासा इत्यत्र धर्मसङ्कीर्तने स्वरूपप्रमाणो उभयजिज्ञासा जननार्थत्वम् अस्ति इति को धर्मः कथं लक्षणः इति जिज्ञासा द्वयं दर्शितम्। अत्र धर्मजिज्ञासा इत्यस्मिन् तत्र धर्मः कथं लक्षणः एकः, द्वितीयः कः धर्मः कः इति जिज्ञासा द्वयम् अपि दर्शितम्। न च लक्षणत्वप्रकारकं जिज्ञासायां विशेषणम् उपादेयम्। असाधारणधर्मत्वप्रकारकत्वापेक्षया नामप्रकारकत्वस्य लघुत्वात्। अत्र लक्षणत्वप्रकारकं जिज्ञासायां जिज्ञासाद्वयमुपाश्रितं लक्षणत्वप्रकारकं प्रकारकत्वं। लक्षणत्वप्रकारकत्वं कः धर्मः? जिज्ञासायां विशेषणम् उपादे जिज्ञासायां कथं लक्षणः? एका जिज्ञासा भवति कः धर्मः कः, द्वितीयः कथं लक्षणः। प्रथमः भवति लक्षणत्वप्रकारकः कः धर्मः, द्वितीयः कथं लक्षणः द्वितीयः।
द्वितीयः लक्षणत्वप्रकारकत्वं जिज्ञासायां विशेषणं न उपादेय। असाधारणधर्मत्वप्रकारकत्वापेक्षया नामप्रकारकत्वस्य लघुत्वात्। कः धर्मः इत्यस्य तत्र धर्माणाम् एकस्तु धर्मः भवति। कः धर्मः तत्र केवलं धर्म एव। धर्म इति पदस्य तत्र नामसङ्कीर्तनम् एव तावत् नाममात्रेण सङ्कीर्तनं धर्मस्य। अपरा भवति धर्मस्य लक्षणानि। किं लक्षणं कथं लक्षणक यज्ञादिरेव धर्मः इति तत्र यत् प्रोक्तं तत्र धर्म इति पदमात्रस्य व्याख्याने तस्य किं जिज्ञासा जननार्थत्वम् अस्ति इति प्रकारकत्वं जिज्ञासायां विशेषणं न उपादेयम्। च लक्षणत्वप्रकारकत्वं जिज्ञासायां विशेषणम् उपादेयम्। असाधारणधर्मत्वप्रकारकत्वापेक्षया नामप्रकारकत्वस्य लघुत्वात्। असाधारणधर्मत्वप्रकारकत्वं भवति तम् अपेक्षा नामप्रकारकत्वं लघुत्वं भवति। कः धर्म इति भवति नामप्रकारकत्वम्। असाधारणधर्मत्वप्रकारकत्वं भवति असाधारणधर्मप्रकारकत्वं भवति कथं लक्षणक विशेषणयोर्घटितघटकभावाभावेन भिन्नविशेषणत्वेन च उपस्थितिलाघवाभावेऽपि वस्तुलाघवसत्वात्। उद्देशपदप्रवृत्तिनिमित्तरूपलक्षणविचारे वस्तुलाघवस्य अपि आदरणीयत्वात्। न चैवम् अतिलाघवात् नाम्ना वस्तुप्रतिपत्तिमुद्दिश्य उच्चारणम् उद्देश इत्येतावदेव लक्षणं स्यात् इति वाच्यम्। अतिलाघवात् वस्तुलाघवस्य उद्देशप्रत्या इत्यादीनपेक्षा एवं न वक्तव्यं यत् अतिलाघवात् नाम्ना वस्तुप्रतिपत्तिम् उद्दिश्य उच्चारणम् उद्देश्य इत्येतावदेव लक्षणं स्यात् इति न वाच्यम्। विदितचैत्रपुत्रलक्षणं तन्नाममात्रजिज्ञासुं प्रति मैत्रनाम चैत्रपुत्र इति वाक्यस्य अपि उद्देश्यत्वापत्तेः। यदि अतिलाघवात् नाम्ना वस्तुप्रतिपत्तिम् उद्दिश्य उच्चारणम् उद्देश्य एतावदेव लक्षणं स्यादिति स्वीकुर्यात् तर्हि विदितचैत्रपुत्रलक्षणम् अमुकः ईदृशः लक्षणवान् चैत्रपुत्रः तन्नाममात्रजिज्ञासुं प्रति किन्तु नाम्ना न ज्ञातं। चैत्रस्य सूनुः ज्ञातं प्रांशुः गौरः पीवरः किन्तु किं नाम वर्तते तद् न ज्ञातम्। अतिलाघवात् विदितचैत्रपुत्रलक्षणं तन्नाममात्रजिज्ञासुं प्रति मैत्रनामा चैत्रपुत्र इति वाक्यस्य अपि उद्देश्यत्वापत्तेः। तो चैत्रपुत्रं लक्षणेन येन ज्ञातं किन्तु यः नाम्ना न जानाति तस्य नाममात्रम् अधिजिगमिषोः प्रति मैत्रनामा चैत्रपुत्र मैत्रः चैत्रपुत्रः चैत्रपुत्रस्य नाम मैत्र इति अस्य वाक्यस्य अपि उद्देश्यत्वापत्तेः। अस्यापि उद्देश्यत्वं स्यात्। नैयायिकमते उद्देश्यत्वं भवति नाममात्रेण वस्तु संकीर्तनं। तो अस्य वाक्यस्य उद्देश्यत्वं भवितुं नार्हति। नाममात्रेण न तु तदतिरिक्तप्रकारेण अपि विशेषणीयम्। तो नाममात्रेण अपि तद अतिरिक्तप्रकारेण अपि नाममात्र वस्तुसंकीर्तन अतिरिक्तमपि यदि कश्चित् प्रकारः स्यात् चेत् तेनापि प्रकारेण तत् अस्य उद्देश्यत्वं न सिद्ध्यति। पदार्थमात्रोद्देशके प्रमाणादिसूत्रे तेषां तत्त्वज्ञानविषयत्वेनापि विशेषणात्। पदार्थमात्रोद्देशके प्रमाणादिसूत्रं प्रथमं सूत्रं न्यायशास्त्रस्य वर्तते। प्रमाणप्रमेय संशय प्रयोजन प्रमाणादिसूत्रे तेषां तत्त्वज्ञानविषयत्वेनापि विशेषणात्।
तत्वज्ञान विषयमपि प्रोक्तं पदार्थमात्रम् और प्रमाणादि सूत्रं पदार्थमात्र उद्देशके येषां प्रमाण इत्यादीनां पदार्थयोः ये प्रमाणादि पदानां यः अर्थः तत् तावन्मात्र उद्देशके प्रमाणादि सूत्रे तेषां तत्वज्ञान विषयत्वेनापि विशेषणात् विदित सामान्य लक्षणं प्रति विशेषोद्देशकेषु प्रत्यक्षानुमानोपमानाः शब्दाः प्रमाणानि इत्यादि सूत्रेषु प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इत्यस्मिन् सूत्रे प्रतिजनकत्वादिनापि प्रमितिजनकत्वादिनापि विशेषणात् च उद्देशमात्रे लक्षणस्यासम्भवापत्तेरिति एतदपि न युक्तम्। प्रमितिजनकत्वादिना अपि विशेषणात् उद्देशमात्रे लक्षणस्य असम्भवापत्तेः एतदपि न युक्तम्। अत्र प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इत्यादि सूत्रेषु प्रमितिजनकत्वम् एकस्तु भवति पदार्थमात्रोपदेशकत्वं तत्त्वज्ञानेन, अपरः विदित सामान्य लक्षणं प्रति सामान्यतया प्रत्यक्ष अनुमान उपमान प्रमाणम् इत्यादि पदानां प्रमाण प्रमेय संशय इत्यादि पदानां सामान्यं लक्षणं ज्ञाते सति अपि विशेषोद्देशके उद्देशकेषु तत्र प्रत्यक्षानुमान उपमान शब्द प्रमाण इत्यादि सूत्रेषु प्रमितिजनकत्वादिनां जनकत्वादिनापि विशेषणात् च उद्देशमात्रे लक्षणस्य असम्भवापत्तेः एतदपि न युक्तं। संशय प्रयोजनादि उद्देश्येषु अव्याप्तेः। तो संशय प्रयोजन इत्यादि उद्देश्येषु तत्र अस्य अव्याप्तिर्भवति। प्रमाणादि सूत्रेपि संशयादि शब्दानां लोकप्रसिद्धार्थपरत्वेन तेषां प्रवृत्तिनिमित्त समर्पकत्व संभवात् न चा प्रसिद्धानाम् उद्देशे नाम विशेषित प्रतिपत्तिरिति तत्सह पाठमात्रात् प्रसिद्धानामपि तथा नियमः। न च द्वितीया युक्तिः अप्रसिद्धानाम् उद्देशे नाम विशेषित प्रतिपत्तिरिति तत्सहपाठमात्रात् प्रसिद्धानामपि तथा नियमः। अप्रसिद्धानाम् उद्देशे ये विशेष प्रतिपत्तिः नाम विशेषित प्रतिपत्तयः भवन्ति तत् सहपाठमात्रात् प्रसिद्धानामपि तथा नियमः न भवति। न च अप्रसिद्धानाम् उद्देशे अविदित विष्णुमित्रं प्रति देवदत्त अविदित विष्णुमित्रं प्रति देवदत्त यज्ञदत्त विष्णुमित्रा भोज्यन्ताम् इति प्रयोगे व्यभिचारात्। यदि विष्णु तत्र यदि नियमः सहपाठमात्रात् प्रसिद्धानामपि यदि अप्रसिद्धानाम् उद्देशः स्यात्, अप्रसिद्धानामपि यदि उद्देशः स्यात् सहपाठः, तो तत्र देवदत्त यज्ञदत्त विष्णुदत्त अविदित विष्णुमित्रं प्रति येन विष्णुमित्रं न ज्ञातं तस्मै यदि एवं कश्चित् ब्रूयात् देवदत्त यज्ञदत्त विष्णुमित्राः भोज्यन्ताम् अस्मिन् प्रयोगे तत् व्यभिचारः भवति। कस्य अप्रसिद्ध उद्देश्य विष्णुमित्रं तो वयं जानामि, किन्तु विष्णुमित्रस्य मित्रः देवदत्त यज्ञदत्त विष्णुमित्रः यत्र अप्रसिद्धानाम् उद्देशे तत्र एकः उद्देशः भवति प्रमाणादिसूत्रेऽपि संशयादि शब्दानां लोकप्रसिद्धार्थपरत्वेन। एकस्तु लोकप्रसिद्धार्थपरः, अपरः विशेषलक्षण उद्देशः। तत्र उद्देश इति पदस्य तत्र संगतिर्भवति न वा? अत्र केवलम् एतावता इह उद्दिष्टस्य ब्रह्मणो यन्निश्चायकं तस्य मीमांसा भवति। तो उद्दिष्टस्य ब्रह्मणः इति उद्देशः किं? नैयायिकमते यत् उद्देशः नैयायिकमते यत् प्रसिद्धं तस्य अत्र खण्डनं क्रियते। तो प्रमाणादि सूत्रे प्रत्यक्षानुमान एकस्तु प्रमाणं भवति प्रमाया विषयः प्रमाणम्, अपरः भवति प्रत्यक्षानुमान उपमान शब्दा प्रमाणानि
तदनन्तरं भवति सूत्र वर्तते न प्रत्यक्ष अनुमान विशेषोद्देशः। किं नाम प्रमाणम्? एकस्तु केवलं साधारणविदित सामान्यलक्षणं। तो अत्र संशय उदयति, संशयः भवति। प्रमाणादिसूत्रे संशयादिशब्दानां लोकप्रसिद्धार्थपरत्वेन तेषां प्रवृत्तिनिमित्तसमर्पकत्वा सम्भवात्। कथं? न च अप्रसिद्धानाम् उद्देशे। अप्रसिद्धानाम् उद्देशे ये यत्र विशेष इति प्रोक्तं तत् अप्रसिद्धं भवति, और यत् प्रसिद्धं भवति तत् प्रमाण इत्यादीनां पदार्थमात्रम्। अप्रसिद्धानाम् उद्देशे नाम विशेष प्रतिपत्तिरिति सहपाठमात्रात् प्रसिद्धानामपि तथा नियमः। अप्रसिद्धानाम् उद्देशे केवलं नाम मात्रेण यस्य यत् प्रतिपत्तिर्भवति तत् सहपाठ मात्रात् प्रसिद्धानामपि तथा नियमः नास्ति। अत्र उदाहरणं कथं नास्ति? येन विष्णुमित्रः न ज्ञातः तं प्रति यदि कश्चित् देवदत्ति यज्ञत् विष्णुमित्राः भोज्यन्ताम् इति प्रयोगे तत्र व्यभिचारः। विष्णुमित्रे उद्देश्यत्वं न भवति, उद्देश्यत्वस्य व्यभिचारः। न च तत्र देवदत्त यज्ञदत्तवद् अत्रापि संशयादिषु लक्षणाकांक्षा कथने न स्याताम् इति वाच्यम्। तत्र देवदत्त यज्ञदत्तवद् अत्रापि संशयादिषु लक्षणाकांक्षा कथने न स्याताम्। तो लक्षणापि न भवति, कांक्षापि न भवति। लक्षणारुकांग यथा धर्मः, कः धर्मः इति लक्षणः, को धर्मः, कथं लक्षणकः। एवं मैत्र विषये अत्र कः मैत्रः, किं लक्षण, कथं लक्षणकः इति अत्र शंका न भवति। यदि अस्मिन् उदाहरणे अत्र उदाहरणे वैषम्यम् आशंक्यते। तो संशयादि देवदत्त यज्ञदत्तवत् अत्रापि संशयादिषु लक्षणाकांक्षा कथने न स्याम्। लक्षणापि न भवति, आकांक्षापि न भवति, तन्न वक्तव्यम्। मैत्रे अप्रसिद्धानाम् उद्देशे अपि सहपाठमात्रात् प्रसिद्धानामपि ग्रहणं भवति। तत् न सुसंगतं। तत् यत् भवतां दृष्टान्ते वैषम्यं वर्तते। कथं वर्तते? यतो हि अन्यत्र वत् अत्र यज्ञदत्त देवदत्त यज्ञदत्तवत् अत्र संशयादिषु लक्षणाकांक्षा न भवति इति न वक्तव्यं। वादिना एवम् आशंक्यते। परीक्षितव्य विशेष सद्भावेन परीक्षितधर्मितया लक्षण परीक्षित धर्मतया लक्षणानुवादोपपत्तेः लक्षण विप्रतिपत्ति निरासार्थत्वोपपत्तेश्च। अत्र लक्षणाकांक्षा कथनं न भवति इति न वक्तव्यं। यतो हि परीक्षितव्य विशेष सद्भावेन उपरि ये दृष्टान्ते परीक्षितव्यः कः? मैत्रः। परीक्षित न मैत्रः नहीं, विष्णुमित्रः। विष्णुमित्रः परीक्षः। तो परीक्षितव्य विशेष सद्भावेन परीक्षाधर्मितया लक्षणानुवादोपपत्तेः। लक्षणायाः अनुवादः उपपन्नम् श्लिष्टं। लक्षण विप्रतिपत्ति निरासार्थत्वोपपत्तेश्च। लक्षणे या काचन विप्रतिपत्तयः भवन्ति, विप्रतिपत्तयः असौ एव तेषां निरासार्थं तेषां निरासः कथं भवति? असौ एव विष्णुमित्रः नान्यः इति। ते लक्षण विप्रतिपत्ति निरासार्थत्वोपपत्तेश्च तन्नाम विशेषितत्वम् अपहाय लक्षणानुवादोपपत्तेः लक्षण विप्रतिपत्ति निरासार्थत्वोपपत्तेश्च तस्मात् नाम विशेषत्वम् अपहाय लक्षणत्व प्रकारत्वं जिज्ञासायां विशेषणं कार्यं इति न ब्रह्मणः उद्दिष्टत्व निर्देशे काचित् अनुपपत्तिः। अर्थात् ब्रह्मण उद्दिष्टत्व निर्देशे अस्त्येव उपपत्तिः।
जिज्ञासायां विशेषणं कार्यम् इति न ब्रह्मणः उद्दिष्टत्वनिर्देशे काचित् अनुपपत्तिः अर्थात् उपपन्नं ब्रह्मणः उद्दिष्टत्वनिर्देशः एतावता स्यात्। इहोद्दिष्टस्य ब्रह्मणः अत्र उद्दिष्टस्य इति पदस्य नैयायिकरीत्या अस्य अस्मिन् शङ्काम् उत्थाप्य तस्य निराकरणं कृतम्। तथापि स्यात् लक्षणत्वप्रकर्गजिज्ञासनोद्देश्य जिज्ञासा जननोद्देश्यकत्ववस्तुसङ्कीर्तनम् उद्देश्य इति वक्तव्यम्। अथापि स्यात् लक्षणत्वप्रकारक यदि लक्षणत्वप्रकारकजिज्ञासायाः जनन उद्देश्यक वस्तुसङ्कीर्तनम् उद्देश्य इति वक्तव्यम्। नैयायिकरीत्यापि वस्तुसङ्कीर्तनं नाममात्रेण वस्तुसङ्कीर्तनम् अपि उद्देश्य इति वक्तव्यम्। न तु लक्षणत्वप्रकारजिज्ञासा जनकवस्तु सङ्कीर्तनमात्र उद्देश्य इति। अत्र किं वक्तव्यं? लक्षणत्वप्रकारकजिज्ञासा जनन उद्देश्यक वस्तुसङ्कीर्तनम् उद्देश्य, न तु यथा नैयायिकादिवत् लक्षणत्वप्रकारकजिज्ञासा जनक न ज्ञान प्रत्यक्षं, न तु लक्षणत्वप्रकारकजिज्ञासा जनकत्व वस्तुः। अत्र भेदः वर्तते। लक्षणत्वप्रकारकजिज्ञासा जनन उद्देशक, लक्षणत्वप्रकारकजिज्ञासा जननोद्देश्यक वस्तुसङ्कीर्तनम् उद्देश्य भवति लक्षणत्वप्रकारकजिज्ञासा जनन वस्तुसङ्कीर्तनं मात्रम् उद्देश्य। यत्र मात्रपदम् अधिकम् अस्ति। जिज्ञासा जननोद्देश्यक अत्र जिज्ञासा जनक वस्तुसङ्कीर्तनमात्रम् उद्देश्य तत्र तन्न भवति, अपि तु लक्षणत्वप्रकारकजिज्ञासा जननोद्देश्यक वस्तुसङ्कीर्तनम् उद्देश्य इति भवति। प्रमाणम् इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इन्द्रियवाक्येषु विषयोच्चरितेषु प्रमेन्द्रियादि संकीर्तनस्य अविदित प्रमादितत्वं प्रति तज्जिज्ञासा जनकत्वेन तदुद्देशत्वापत्तेः। न च ब्रह्मजिज्ञासा सूत्रे न ब्रह्म संकीर्तनं लक्षण जिज्ञासा जननार्थं किं तर्हि विषय प्रयोजन प्रतिपादनार्थम् इत्येतदपि प्रमाणात् उद्देश्य प्रतिबन्ध्यैव निरस्तम्। तदपि विषय प्रयोजन प्रतिपादनार्थमेव। तद्यदि लक्षण जिज्ञासा जननार्थमपि इदमपि तथास्तु। अपि च अत्र ब्रह्म संकीर्तनस्य लक्षणानुसारेण अनुद्देशरूपत्वेपि किं तद्ब्रह्म यज्जिज्ञास्यम् इत्युद्देश्यकार्यलक्षणजिज्ञासा जनकत्वं तावदस्ति इष्ट्यनङ्गस्यापि गोदोहनस्येव तदङ्गचमसकार्यजनकत्वं तथा च तावदस्ति तावदस्ति इष्टि अनङ्गस्य गोदोहनस्य इष्ट्यङ्गत्वं नास्ति। गोदोहनस्य इष्ट्यङ्गत्वं नास्ति। तदङ्गचमसकार्यत्वजनकत्वं इष्ट्यनङ्गत्वे सति अपि तदङ्ग गोदोहनस्य अंगभूतं चमसकार्यं जनकत्वात् तस्य जनकत्वात् अस्त्येव। किं तथा उद्देशकार्यलक्षणजिज्ञासा जनकत्वं तथा च गुरुमतानुसारेण गोदोहन प्रयोगयुक्तायाः इष्टेः किंचित् अंगवैकल्येपि तत्कार्योपकारशालित्वं समग्रांग व्यवहारवत् अनुद्देश्योऽपि ब्रह्मण उद्देश्यकार्यलक्षणांग लक्षणाकांक्षाशालित्वात् उद्दिष्टत्व निर्देशः। तदाकांक्षानुसारेण अवसर संगतिश्चोपपद्यते इत्यास्तां विस्तरः। गुरुमतानुसारेण गोदोहन प्रयोग युक्ताया इष्टेः किंचित् अंगवैकल्येपि
यथा पूर्वं प्रोक्तम् अनङ्गत्व इष्ट्यनङ्गत्वेपि तु तत्र किञ्चित् अङ्गवैकल्यं भवति। यमसाधिकारिजनत्वे अङ्गत्वं भवति गोरोहनस्य, इष्ट्यनङ्गत्वे सति अपि ईषदङ्गवैकल्यं भवत्येव। तत्कार्य उपकारकशालित्वादि समग्र व्यवहारवद् अनुद्देशेपि, यद्यपि समग्र व्यवहारवत् यथा इष्ट्यनङ्ग अंगत्व व्यवहारवत् समग्र अंगित्व व्यवहारवत् अनुद्देशेपि ब्रह्मण उद्देश कार्यलक्षणाकांक्षा शालित्वात् उद्दिष्टत्व निर्देशः भवत्येव। तदाकांक्षानुसारेण अवसर उपपद्यते इत्यास्तां विस्तरः। ओम नमो अहमर्थाय शुद्ध लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमेष्ठिने शिवाय परमात्मने नमो नारायण। रामसाई महोदय, रामसाई जी स्वामी प्रणमः। भवतां मोबाइल इत्यस्मिन् आगतः किम्? अहम् अन्वेषयामि स्वामी। त्रिपुरा रहस्यम्। एतत् त्रिपुरारहस्यं स्वामिपद। त्रिपुरा रहस्यं, त्रिपुरा महात्म्यं, त्रिपुरा रहस्यं ज्ञानखण्डं, त्रिपुरा रहस्यं ज्ञानखण्डं जी स्वामिपद। अस्य द्वितीयः अध्यायः भवता आरभ्यते। प्रथमे अध्याये द्वितीये अध्याये ओम सिन्दूरारुण विग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीं आपीतवक्षोरुहां पाणिभ्यां मलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। प्रथमे अध्याये हारितस्य भगवतः मुनेः निकटं सकाशं स्वामिपदः पृष्ठं किमस्ति? भगवतः अस्य परशुरामस्य गमनं भवति। तत्र भगवान् हारितः दत्तात्रेयेण भगवता यथा ते उपदिष्टाः भगवत्तत्त्वं तस्य उपक्रमः वर्तते। एकविंशत् पृष्ठे द्वितीय प्रथमोऽध्यायः अस्माभिः यः अधीतं। जी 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 स्वामिपदः। केवलं श्राव्यते भवता, दूरस्थलानाम् एव तावद् विचारः भविष्यति, केवलं निगदेन पठ्यते। जी जी। अथ द्वितीयोऽध्यायः इत्याज्ञप्तो अस्य श्लोकस्य पूर्वोत्तरार्धयोः पुस्तकयोः विपर्यस्तः पाठः। जामदग्न्यः प्रणम्यात् सुतं मुनिं प्रस्थया वनतो भूत्वा सम्पृष्टुम् उपचक्रमे। अत्राध्याये वेदमितैः पद्यैः कर्तव्यदूषणं क्रियते सुविचारस्य जनस्तुतिरपीयते प्रच्छा इत्याज्ञप्तः प्रशयः विनयः। भगवान् गुरुनाथार्यः सर्वज्ञः करुणानिधे पुरा मे नववंशेषु क्रोधः कारणतो ह्यभूत् स्वस्य निर्वेद प्राप्ति प्रकारमाह पुरेति तद्भूयो निहितं छात्रं सगर्भं सस्तनन्धनं मया तिसप्तकृतो वै छत्रासृग्भरिते हृदये तत्र क्रोधात् हेतोः संकल्पिताः पितृगणाः तुष्टा मद्भक्तिगौरवात् मत्क्रोधं शमयामासुः शान्तः पित्राज्ञाप्यहम् सम्प्रत्योध्यात्मध्यास्ते यः श्रीरामो हरिस्वयं
क्रोधांधस्तेन भूयोऽहं सद्गतो बलदर्पितः तेन दर्पात् भगवता चावितस्य पराजितः जीवन कथंचित् कथंचिन् ध्यातो ब्रह्मण्येनानुकंपिना अथ माम उपसंप्राप्तो निर्वेदः परिभावितं ततोत्यन्तं पथिमया बहुधा परिदेवितं प्रलपितमित्यर्थः संवर्तमवधूतेन्द्रं मार्गे कस्मात् समासदं भस्मच्छन्नाग्निवत् गूढ़ं कथंचित् अविदं तदा संतप्त इव निहारं तं सर्वांग सुशीतलं संगम्यैवातिशिशिरं अभावमासादयं तदा कीदृशं संवर्तं कथं विधो रामो आसादितवान् तदाह संतप्तेति संगमफलमाह संगम्येति मया स्वस्थिति मा पृष्ठः प्राहामत सुपेशलं सुसार पिंडवत् सर्वं निष्कृष्य सुंदरं सर्वं स्वसार पिंडोपमुष्टम सुसार पिंडवत् इति मुद्रणा भव्यः जी संपदः केषाञ्चित् पदसंगतिः सम्यक् न लगे सुसारम् इति सम्यक् सारं पिंडवत् जी हस्तामलकवत् इति तात्पर्यं संपदः सुसारं पिंडवत् इति तात्पर्यं अत्यन्तं पिच्छलतया स्पष्टतया इति तात्पर्यं पेशलं सुन्दरं सर्वं प्रश्नार्थमिति नाहं तदसकं स्पष्टुं रङ्को राज्ञीं यथा तथा भूयः सम्प्रार्थतः सोऽथो भवन्तं मे विनिर्दिशत विनिर्दिशत इति तकारः हरन्ते न भवितव्यं सम्पूर्णं भवितव्यं विनिर्दिशत इति आशीर्लिङ्गं वर्तते लोट लकारः स्वल्पतः लोट लकारः मध्यम पुरुष विनिर्दिशत निर्दिशत इति तकारः साचकेन भवितव्यं तत् संवर्तोत्तम रङ्कः दरिद्री इत्यर्थः तद्भवच्चरणद्वन्द्वं तन्मे अंधो तद्भव इति पंक्तिक्रमः तत् आसादितं मया अंधो नाम अंधो जनसमायोगमिव अत्यंत सुखामहम् इत्यर्थः जनसमायोगम इव अत्यंत सुखावहम् अंधेनिति क्या अंधष्टान्तः इत्यर्थः यथा अंधः तद्भव चरणद्वन्द्वं तन्मे अंधो तद्भव इति अंध इत्यस्य व्याख्यानं करोति जन समायोगम इव अत्यंतं सुखावहम् स्वामिपदास्य न लगति अंध इत्यस्य कथं तात्पर्यम् अवसादितम् ये कालम श्लोक संख्या द्वितीय अध्याय से श्लोक संख्या स्वामिपदः पृष्ठे 24 तत् द्वादश श्लोकः द्वादश श्लोके अंतिमा पंक्ति स्वामिपदः तद्भवच्चरणद्वन्द्वं तन्मे अंधो तद्भव इति पंक्तिक्रमः अत्र पंक्तिक्रमः अन्वयः तदा साधितं मया अंधो जनसमायोगम इवात्यंत सुखावहम् जी जी अति कथं सम्पदा तत् तन्मे न विदितं नाहं तदशकं स्पृष्टुं रङ्को राज्ञीं यथा तथा जी जी यः संप्रार्थितः सोऽथ भवन्तं मे विनिर्दिशत् तत् संवर्तोक्तं संवर्तकेन अत्र संवादः भवति संवर्तकः जी जी संवर्तकः ऋभुनिधाग संवर्त अरुणेः गुरुः संवर्तकः अच्छा शिष्यः संवर्तकः हारितयोः संवादः हारितयोः दत्तात्रेयस्य
तद्भवत् चरणद्वन्द्वं तन्मे अंधो तद्भवत् चरणद्वन्द्वं तन्मे अंधो तद्भव इति तन्मे चरण तद्भवत् चरणद्वन्द्वं तत आसादितं मया। ये प्रकोष्ठे यद् लिखितं तत् तत् निरस्यताम्। तद्भवत् चरणद्वन्द्वं तत आसादितं मया भू जनसमायोगं विवात्यन्त सुखावहम्। तद्भवत् चरणद्वन्द्वं नाम उन्मीलनं भवति गुरोः चरणयुगलयोः आसादनेन। अन्धो जनसमायोगम् इव अंधस्य अपि जनसमायोगः यथा जायेत ते अत्यन्त सुखावहं तव चरणद्वन्द्वं मया आसादितम्। तन्मेन विदितं किञ्चित् संवर्तं मुनिराहयत् श्रुतं माहात्म्यमखिलं त्रिपुरा भक्तिकारकम्। तत्संवर्तकोक्तं श्रवणाधिकारं स्वस्मिन्नाश्रितम् इति। सा भवतु रूपिणी देवी नित्यं समाहिता एवं मे वर्तमानस्य किं फलं समवाप्यते भवद्रूपिणी गुरुरूपिणी गद्यं वर्तते। चतुर्दशमः श्लोकः अस्य ये श्रीनिवास भट्ट इति नामधेयेन केनचित् विदुषा टीका प्रणीता। सा भवद्रूपिणी देवी हृदि नित्यं समाहिता एवं मे वर्तमानस्य किं फलं समवाप्यते भवद्रूपिणी गुरुरूपिणी फलस्य देवताकारचित्तवृत्तिः प्राप्तत्वात् पुनरुपासनं पिष्टपेषणवत् इत्याह। किं फलम् एवं मे वर्तमानस्य भवते भवतां चरणाश्रितस्य मम अन्यत् किं फलम् अर्थात् अन्यत् किमपि फलं नास्ति। अहं कृतकृत्योऽस्मि। भगवन् कृपया ब्रूहि। यत् संवर्तः पुरावदत् अविदित्वात् तन्नास्ति क्वचिच्च कतकतता इति। क्वचिच्च स्वामिपदः दीर्घः अपभ्रंश पाठः। क्वचिच्च कतकतता इति तात्पर्यम्। किं संवर्तोक्तेन उपासनमेव कुर्वीति चेदाह। किं संवर्तोक्तेन उपासनमेव कुरु इति चेदाह इत्याह अविदित्वा। संवर्तकस्य आशयः मया अनधिकारित्वात् तदानीं सम्यक्तया अधिगन्तुं न शकितम्। तदुक्तम् अविदित्वा तु अग्रे पठ्यते। तदुक्तम् अविदित्वा तु यच्च क्रियते मया तद्बालक्रीडनमेव प्रतिभाति समन्ततः। तद अविदित्वोपासना यन्मया कर्म सर्वं व्यर्थमित्याह तदुक्तमिति। अविदित्वा ये एवं रहस्यत्रयं तथा योगिनी हृदये लिखितं रहस्य संकेतत्रयम् अविदित्वा यः श्रीचक्रम् उपासते तस्य केवलं बालक्रीडनवत् एव भवति। तस्य सर्वं व्यर्थं गच्छति। पुरा मया हि बहुशः कृतभिर्दक्षिणोच्छ्रयैः प्रभूतात् नगणैरिष्ट्वा प्रभूतान्नगणैरिष्टा देवाः ननु न व्यर्थं कर्मादीनां फलसत्त्वात् इति च न इत्याह। रहस्य भवत्याः त्रिपुरसुन्दर्याः रहस्यम् अविदित्वा यत् मया पूजा अर्चना इत्यादिकं कृतम् उपासनादि कृतं तत्सर्वं मोघं गतः इति न मन्यते। न मास्तु ननु न व्यर्थं कर्मादीनं फलसत्त्वादिति चेत् न। मीमांसकमते कर्म यदि कर्म अनुष्ठितं तदेव कर्म एव तस्य फलं। तन्न पुरा दक्षिणानाम् उच्छ्रयः आधिक्यं येषु तद् अग्रे कश्चित् आख्यायिका वर्तते। श्लोकः वर्तते तदनन्तरं ये अस्य पाठः वर्तते तस्य व्याख्या वर्तते। अच्छा जी। तत्फलं पुरा मया हि बहुशः कृतभिर्दक्षिणोच्छैः प्रभूतान्नगणैरिष्टा देवाः शक्रमुखा ननु च व्यर्थं कर्मादीनां
फलसत्त्वादिच्चेन्नित्याः पुरेति दक्षिणाम् केवलम् उच्चयः अस्य आधिक्यम् मूलश्लोकम् एव तेषु। पठ्यताम्। यत्र क्लिष्टं भवति तत्र अच्छा अच्छा टीकाम् अवलोकयिष्यामः। जी स्वामी पद तदल्पफलमेवेति श्रुतं संवर्तकक्रमः वक्रतः मन्ये तदहमल्पं यत्तु दुःखमेवेति सर्वथा असुखम् जी स्वामी पद असुखं नहि दुःखं स्यात्। एकं क्षणं स्वामी पद असुखं नहि दुःखं स्यात् दुःखमल्पं सुखं स्मृतं यथा सुखात् ते दुःखं भवेत् गुरुतरं किल नहि तावदेव चैतस्मात् अधिकं चास्ति वैभवम् मृत्युपयोगे यद्भूयो न तत् स्यात् कदाचन ज्ञानेन नहीं एवमेव भवेद्यन्वे एवमेव भवेत् जन्मे क्रीते त्रिपुरा विधौ बालक्रीडेव मे भाति सर्वं तन्मानसं यतः मे मानसं एतद्युक्तं सर्वं बालक्रीडनवत् तत् भाति। जी एतद्युक्तं तु भवता कर्तुं तत् वा तस्याः नहीं स्वयं पदः एतद्युक्तं उपासनस्य भवता कर्तुं तत् स्यादितोऽन्यथा नियतं हाँ चाप्यन्यथा तद् जी वचोभेदसमाश्रयात्। समाश्रयात् अस्य ये पठ्य उपासनस्य कर्मतुल्यतामाह एतदिति तदुपासनं वचोभेदः शास्त्रभेदः जी शास्त्राणां विधित्वेन भवदुक्तप्रकारेण अन्यथा वा नियमेन अनियमेन हाँ वा कर्तुं शक्यम् इत्यर्थः। जानतो अनियमेन जानतो वा वापि बलिपूजा तथा शक्यमित्यर्थः शिष्याहं भक्त्या बलिहोमं तथा कृतम्। जी आलम्बभेदतः जी जी आलम्ब भेद तस्यापि जी आलम्ब इति भेदतः तात्पर्य मतभेदतः स्वामी पद आलम्ब भेद तस्यापि आलम्बनस्य विविधं आलम्बन यस्मिन् प्रतिपद्यते विग्रह कथमेतत् चित्र मणि यन्त्रादौ आलम्बनं भवति चित्तालम्बनम् आलम्बन भेदतश्चापि जी विविधं जी प्रतिपद्यते कथमेतत् क्रतुसमम् असत्यफलसम्मितम्। हाँ शालग्राम नार्मदाद्यल अवलम्बन भेदेन च अन्यथा कर्तुं शक्यम्। एवं अनेकधा जी जी प्रतिपद्यमानत्वात् कृत्वादिकर्मसमम् उपासनम् असत्यफलत्वेन सम्मितं निश्चितं क्रतुसमं न कथं भवेदिति शेषः। जी अत्र उपासना क्रतु यज्ञादि इत्ये अनयोर् भेदः प्रतिपाद्यते। जी अप्यसत्यात्मकं यस्मात् जी कथं सप्तसमं भवेत् अथापि नित्यं वा नित्यं कथं नित्यं कथा अथापि कर्तव्यम् नित्यं कर्तव्यम् एतस्या एतन्नास्यावधिक्वचित् नास्यावधि लक्षितोऽस्ति। मानसत्वात् स्वरूपोऽपि असत्यं यस्मात् तस्मात् कथं सत्यफलजनकं भवेत् नास्तकृतः कृतेन मुण्डक इति वचनादिति अप्यसत्यात्मकं भावः यस्मात् कथं सत्यसमं भवेत् अथापि हम्म, अथापि नाम तथापि जी तथापि नित्यं कर्तव्यम् एतन्नास्यावधि क्वचित् तस्य कियत् अवधिकं करणीयं ताप्रायणात् उपासना इति जी ब्रह्मसूत्रे वर्तते। अच्छा अच्छा लक्षितो मे स भगवान् संवरतः सर्वशीतलः कर्तव्यलेशविषं विषज्वाला विनिर्गतः। जी तत्र संवर्तः आरुणिः रिपुः निदाघः इति जीवन्मुक्ताः सन्तः भगवत्याः ब्रह्मविद्याया उपासका अभूवन्। तत्र संवर्तः तत्र अर्थान्तरूहे संवर्तकाग्निः अपि संवर्तः भवति। जी तो किम् अत्र संवर्तकाग्नि इति पर्यायः व्याव्रियते तद्व्यावर्तनाय कथ्यते लक्षितो मे स भगवान् संवर्तः सर्वशीतलः। संवर्तः तु अग्निर्भवति सर्वदाहकत्वं किन्तु अस्य जी गुरुरूपः सर्वशीतलः जी कर्तव्यलेशविषम विषज्वाला विनिर्गतः। जी ये कर्तव्यलेश रूपी वैषम्यं यद् भवति तदेव विषः तस्य ज्वाला विनिर्गतः। यत् कर्मबन्धः विद्याकामकर्मरूपो विषयस्य ज्वालातः विनिर्मुक्तः सर्वशीतलः भगवान् संवर्तः अद्य मया दृष्टः। जी हसन्निवलोकतन्त्रं लोकतन्त्रमभयं मार्गमाश्रितः
बने दावाग्नि संकीर्णे इमाम्बुष्ठ गजोपमः न च स केवलं मूढ़ः पाप फलभाग यतो भयं मार्गमास्थितो लोक व्यवहारम हसन निवासित। टीका टीका केवलम दुरूह टीका स्पष्टम सर्वकर्तव्य कैवल्यामृत संस्वादिनन्दितः कथमेतां दशां प्राप्तो यच्चाह मामाह तत्पुरा कर सर्वमेतत्। जी जी आगे पठामि संपदः सर्वमेतत् सुकृपया गुरु में भक्तुमर्हसि कर्तव्य काल भुजग निगीर्णं मां विमोचय किमे विमोचय। ये श्रीचक्रार्चने यदस्माभिः क्रियते जी जी किं भवति कृत्यं जुहोमि स्वाहा कृत्यं जुहोमि स्वाहा जी जी तदत् कर्तव्यकालभुजग निगीर्णं मां विमोचय। जी जी इत्युक्ता चरणो मूर्ध्ना गृहीत्वा दण्डवन्नतः अदृष्ट्वा तथा भूतं भार्गवं मुक्तिभाजनम् ततः तथा परशुरामयोः संवादः अत्र वर्तते। जी दयमानस्वभावोऽथो दत्तो वक्तुमुपाक्रमत तस्य भार्गव धन्योऽसि यस्ते बुद्धिरीदिशि। न एतावता जी दत्तात्रेय और भार्गवयोः दत्तात्रेय ऋभुः दत्तयोः संवादः आसीत् एतावत् 19 श्लोकपर्यन्तं। ततः अग्रे दत्तात्रेय परशुराम संवादः वत्स भार्गव धन्योऽसि यस्य ते बुद्धिरीदृशी। तथा अब्धौ निमज्जतो नौका संप्राप्तरिव संगतः एतावदेव सुकृतिः क्रियाभिरुपसंगतः स्वात्मानमारोहयति पदेश परम पावने सा देवीति पुरा सर्वहृदयाकाशरूपिणी अनन्य शरणं भक्तं प्रत्येवं रूपिणी दूतं हृदयान्तः परिणता मोचयेत मृत्युजालतः यावत् कर्तव्यमेतालान् न बिभेति दृढं नरः न तावत् सुखमाप्नोति बेतालाविष्टवत् सदा। नृणां कर्तव्यकाला हि सन्दस्तानां कथं शुभं करालगरलज्ज्वालाक्रान्ताङ्गानां युक्वचित्। ये कर्तव्य काला ही तो संदष्ट कर्तव्य काला ही भवति नियति संकोचः। जी जी किंचित कर्तव्य संसर्ग जी कर्तव्य संसर्ग मूर्छितं पश्य वै जनक जगत् अंधीभूतं न जानाति क्रियां स्वस्य हितात्मिकाम् अन्यथा चेष्टते भूयो मोहमापद्यते पुनः एवं विधो हि लोकोऽयं कर्तव्य विषमोचितः अनादिकालितो भीमे पच्यते विस्सागरे यथा केचित् पथिकाः प्राप्ता विन्ध्यं महानगम एवं मोहो जीवस्य। जी जी अग्रे सुधाभार समाक्रांताः फलानि दशुर्वने विषमुष्टिफलान्यासु तिन्दुकस्य फले हया विषमुष्टिफलं भवति। जी जी विषमुष्टिफलं भवति किं नाम ये तद् किं वर्तते तस्य कश्चित् ज्वरे तस्य ज्वरादौ सेवनं भवति। अच्छा विषमुष्टिफलान्यासु तिन्दुकस्य फले हया तिन्दुकं भवति काजु इति पदवाच्य। जी अच्छा अच्छा तत्सदृशम् एव विषमुष्टिफलं भवति कुचैला इति देशभाषायां। जी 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 कुचिला जी कुचैला हाँ कुचिला देशभाषायां कुचिला भवति। अस्य तिन्दुकस्य काजु इत्यस्य भ्रमे तेन विषमुष्टिफलं भुक्तम्। जी जी तत्र विन्ध्याचले सम्प्राप्य। अच्छा अच्छा अन्धीभूता विचिकित्सतः तद्विशोष्ण प्रशान्तये अविदित्वा मुष्टिफलं तिन्दुफलनिषेवणात्। मया मुष्टिफलं भक्षितम् इति अविदित्वा मुष्टिफलम् इति स्थाने तिन्दुफलं विषमुष्टिफलं भुक्तम् इति न जानाति। जी अप्त्वा ज्वालां निजे देहे
एवं ततः ततः मत्वा ज्वालां निजं देहे धत्तूरफलमहासदुः भ्रान्त्या जम्बीरबुद्ध्या तत्सर्विरा सर्विरासीत् सुभक्षितम्। सर्वी की सर्पी ही की मसा संपदा जम्बीर बुद्धा सर्वी बुद्ध्या तत् सर्वी सर्वी की मासी संपद सर्वी सर्वी नाम कश्चित् फलं भविष्यति। अच्छा अच्छा नहीं, मत्वा ज्वालां निजं देहे धत्तूरफलमासदु। जी जी तत्र ये किं भवति, ये तिंदु फल में हाँ, तिंदु तिन्दुफलं भुक्त्वा स अंधा जाता जी जी और शरीरे दाहः भवति। जी जी दाहस्थाने पूर्वमेव अन्धः, तो धत्तूरफलम् आदाय जम्बीरबुद्ध्या निमु जी इति मत्वा जी हाँ तेन स भक्षितम्। जी जी पुरा एव तस्य विषतिन्दुकभक्षणेन शरीरे दाहः भवति स्म, अन्धत्वम् आगतः। इदानीं धत्तूरफलं भूय एव भक्षितम्। जी जी उन्मत्तास्ततो भुवन मार्गाद्भ्रष्टास्ते तदा अन्धीभूतादिगहने पतन्तो निम्न भूमिषु मुष्टिभिश्च शिलाभिश्च काष्ठैर्जघ्नुः परस्परं नहीं शिलाविश्व काष्ठैर्जघ्नुः परस्परम् छिन्न सर्वांगा धत्तूरं भुक्त्वा जम्बीरबुद्ध्या बाहुर्पादकाः धत्तूरं भुक्त्वा स तु वरातः तत्सान्योन्यं अन्धः जातः कलहं अंधा जाता चक्रुः अंधीभूतः अति निम्न भूमे खाते गह्वरे निपतितः। कंटकैश्चिन्न सर्वांगा संपूर्ण कंटकेभ्यः सर्वाणि अंगानि छिन्नानि विशीर्णानि हस्तं भग्नं उरुः भग्नं पादौ भग्नौ अधिक्षिपन्ति क्षिपन्तश्च अन्योन्यं कलहं चक्रुरुच्यकैः। तत्र बहवः आसन्, एक एव न, अंधीभूतः बहुवचनम् अस्ति। जी जी ये को आसीत् को आसीत् को आसीत् मुष्टिभिश्चिलाभिश्च काष्ठजघ्नुः परस्परम् अथ ते दीप्त सर्वांगाः पुरं कञ्चित् समासदुः निशीते दैववशतः पुरद्वारमुपायुः पुरद्वारादिपालैस्ते प्रतिरुद्धा प्रवेशने देशकालानभिज्ञानात् कलहं चक्रुच्चकैः अथ प्रहृता द्वारपालैः ततरां तदा पलायनपरा बभूवुः परितस्तुते परिता परिखे केचित् भक्षितामकरादिभिः केचित् खातेषु कूपेषु पतिता प्राणमुत्सजुः अपरे तैर्विनिहिताः केचित् जीवं गृहं गताः एवं जनाः हितेच्छाभिः कर्तव्यविषमोचिताः अहो विनाशं यान्तु चेत् मोहेनान्धीकृता खलु धन्योऽसि भार्गवत्वं तु एतावता दृष्टान्तमासीत्। इदानीं दाष्टान्तं, दाष्टान्ते युज्यते धन्योऽसि भार्गवत्वं त्वं तु यस्माद् अभ्युदयं गतः विचारः सर्वमूलं हि सोपानं प्रथमं भवेत् मोहसागरोत्तीर्णात्वात् परश्रेयो महासौधप्राप्तो जानीहि सर्वथा सुचारं ते मोक्षप्राप्तिः कस्य कथं भवेत् यत एव अविचारः परो मृत्युर् अविचारहता जनाः विमर्शकरी जयति सर्वत्राभीष्ट संगमात् अविचारहता दैत्याः सर्वशः विचार परमादेवाः सर्वतः सुखभागिनः तदा विचाराद् विष्णुमाश्रित्य जयन्त प्रत्यरीन् सदा विचारः सुखवृक्षस्य बीजमङ्कुरशक्तिकम् देवाः प्रत्यरीन् दैत्यादीन् जयन्ति विचारेण पुरुषः सर्वतोऽधिकः विचारात् विधिरुत्कृष्टो विचारात् पूज्यते हरिः सर्वज्ञस्तु विचारेण शिवासीन् महेश्वरः अविचारान्मृगासक्तो रामो बुद्धिमताम्बरः परममापदं प्राप्तो विचारादत्तवारिधिं बद्ध्वालङ्कापुरीं रक्षो गणाकीर्णां समाक्रमत अविचाराद् विधिरपि मूढो भूत्वाभिमानतः शिरच्छेदं समागमत इति संस्कृतमेव ते महादेवो विचारेण वरं दत्त्वा सुरायते वै
भस्मीभावात् स्वस्य भीतः पलायन परो भवत अविचारात् धरि पूर्वं भृगुपत्नीं निहत्य तु शापेन परमं दुःखम् आप्तम् अत्यन्त दुस्सहम् एवमन्ये सुरा देवा यादुधाना नरः मृगाः अविचारवशादेव विपदं प्राप्नुवन्ति हि महाभागास्ते हि धीरा यान् कुत्रापि च भार्गवो विजहाति विचारो नो नमस्तेभ्यो निरन्तरम् ओम कर्तव्यमविचारेण प्राप्य मुह्यन्ति सर्वतः विचार्य कृत्वा सर्वेभ्यो मुच्यते पारसंकटैः अकर्तव्यमेव दुःखम् अविचारात् कर्तव्य एवं लोकाश्चिरादेशो विचारः विचारसंगतो भवतो यस्य विचारो यावत् स्यात् कुतस्तावद् विमर्शनम् विचारयोर्विरोधं संदृष्टान्तम् आह यस्य इति तत्र विमर्शन कुतस्तावत् एवं लोकाश्चिरादेशो विचारः संगतो भवत् सर्वत्र नानाविधेभ्यः आख्यानेभ्यः अविचारेण आपदा भवन्ति और विचारेण वस्तुसिद्धिर्भवति तत्र विवेकचूडामण्यां लिखितं वस्तुसिद्धिः विचारेण अत्र विचारस्य स्तवनार्थं विचारस्य स्तुत्यर्थम् एतावता ज्ञासितं यस्य विचारो यावत् स्यात् यावत् अविचारः तावत् विमर्शनं कुतः न कुतोपि एकस्य भार्यवे वर्तते सहसा विदधीत न क्रियाम् अविवेकता कथं स्यात् साधनं अविवेकता परमापदं विवृष्यशीलिनां किं वर्तते सहसा विदधीत न क्रियाम् अविवेकता परमापदां पदम् अग्रे भविष्यति ग्रीष्म भीष्म करातप्ते भीष्म करा तप्ते मरौ क्व शिशिरं जलम् एवं चिरा विचाराग्नि ज्वालामाला परिवते ओम विचारशीतलस्पर्शा कथं स्यात् साधनं विना साधनं तो एकमेवात्तो परमं श्रवतोऽधिकम् ओम साधनं प्रसिद्धं सर्वभृत् पद्मनिलय देवतायाः पराकृता तां विना सद् कथं कस्य महाश्रेयः सुसाधनः विचारार्को विचारान्धो महाध्वान्त निर्वरणः तत्तमूलं भवेत् भक्त्या देवता परिराधनम् अंधस्य नमान्धस्य महाध्वान्तं सूर्याद्यन्यो तत्कृपायाम् ओम राधिता परमा देवी सम्यक् तुष्टा सती तदा विचार रूपता याति चित्ताकाशे रविर्यथा देव विचार चित्ताकाशे रविर्यथा तस्मान् निजात्मरूपां तां त्रिपुरां परमेश्वरीं सर्वान्तर निकेतां श्रीमहेशीं चिन्मयीं राधिता परमा देवी सम्यक् तुष्टा सती तदा विचार रूपतां याति चित्ताकाशे रविर्यथा अत्र विचारः नाम भगवत्या एव रूपम् इति अभिप्रीयते देवताराधना राधिता यदानीं परमा सम्यक् तुष्टा सती यदानीं परमा देवी पराशक्तिः यदानीं आराध्यते सा एव विचाररूपेण चित्ताकाशे उदयति विचारोदय प्रकारं माह राधिता कृपया स्वयमेव विचार रूपा भवति इत्यर्थः कूपोत्पत्तेः कृपोत्पत्तेः पूर्वं सैव अविचार रूपा आसीत् दुर्वृत्त शमनं तव देवी शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यै वीर्यं च हन्तिर्हृदेव वैरिष्वपि प्रकटितैव दयात्वेन अतएव चंडी स्तवे संसार बंध हेतुश्च सैव सर्वेश्वरीश्वरी मोहिताश्चैव मोहमेशन्ति चापरे तां ये संसार बंधु हेतुश्च सैव सर्वेश्वरीश्वरी इति प्रथमेऽध्याये वर्तते चण्डीस्तवस्य पूर्वे अस्य महात्म्य खंडे भी चण्डीस्तवं वर्तते सप्तशत्या कथा वर्तते
तत्र तस्मान् निजात्मरूपां ताम् एक सेकंड प्रथम आराधेद अकापट्यात् सद्गुरुद्वारतः क्रमात् नहीं आराधने तस्मान् निजात्मरूपां तां त्रिपुरां परमेश्वरीं तस्मान् निजात्मरूपां तां त्रिपुरां परमेश्वरीं सर्वान्तरनिकेतां श्रीमहेशीं चिन्मयीं शिवाम् आराधयेत् अकापट्यात् सद्गुरुद्वारतः क्रमात् आराधनेऽपि मूलं स्यात् भक्ति श्रद्धा च निर्मला तत्रापि मूलं माहात्म्यश्रवणं परकीर्तितम् अतस्ते प्रथमं रामो माहात्म्यं सम्प्रवर्तितम् येन श्रुतेनाधुना त्वं प्राप्तवानसि मङ्गलम् विचारं श्रेयसो मूलं यस्मात् तेन हि भीरितः विचारोदय पर्यन्तं भयमस्ति महत्तरम् अविचारात्मदोषेण ग्रस्तस्य प्रतिवासरं यथा हि सन्निपातेन ग्रस्तस्य औषधसेवनात् अपि तावत् भवेत् भीतिर् यावद्धातोरशुद्धता ओम यावद्धातोरशुद्धता प्राप्ते विचारे परमे फलितं जीवितं नृणां यावसु जन्मसु नृणां विचारो न भवेत् परः तावन्तो जन्मतरवो बन्ध्या विफलहेतुतः स एव सफलो जन्मवृक्षो यत्र उपमण्डूकसदृशा ये नरा विमर्शनाः यथा कूपे समुत्पन्नो भेको नो वेद किंचन शुभं वाप्यशुभं वापि कूपे एव विनश्यति तथा जना अपि वृथोत्पन्ना ब्रह्माण्डकूपके शुभं वाप्यशुभं वापि न विदुः स्वात्मनः क्वचित् उत्पद्योत्पद्य नश्यन्ति न जानन्ति स्वकं हितं दुःखेषु स्वयं प्राप्य माहात्म्यं पच्यन्ते सृष्टिभावगे दुःखेन क्लिश्यमानाश्च न कथञ्चित् त्यजन्ति तत् तथा शतघातैस्ताडते वासविमनुयात्येव तथा त्वं तुदां विचारात्म जनः पारं दुःखस्य संगतः तथेति संसरणं घोर संसार प्रवृत्तिं भूयः क्लिश्यमानोऽपि न त्यजति इत्यर्थः त्वं तु राम विचारात्मा पारं दुःखस्य संगतः हे राम हे परशुराम भगवान् हरिता कथयति त्वं विचारेण अस्य दुःखस्य परं पारं प्राप्तः इति श्रीत्रिपुरारहस्ये ज्ञानखण्डे विचारमाहात्म्ये द्वितीयोऽध्यायः ओम सिन्दूरारुणविग्रहां त्रिनयनाम् ओम सा देवी जगदम्बिका भगवती श्रीराजराजेश्वरी विद्या करुणानिधि भूयात् सदा एकमध्यायम् अच्छा नारायण अद्य अष्टमी अद्य अष्टमी हाँ जी अष्टमी अष्टमी जी करिष्यामः नारायण नमो नारायण प्रणम ओम नमो वासुदेवाय। श्री